विज्ञान खान की। धर्म भक्ति विज्ञान खान की। आरती अति पावन पुराण की। आरती अति पावन पुराण की। महापुराण भागवत निर्मल। महापुराण भागवत निर्मल। गौरी के लाडले महिमा तेरी महान। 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 करता है सबसे पहले महाराज लगा रहे हैं। सारे जहां गौरी के लाडले महिमा तेरी महान। गौरी के लाडले महिमा तेरी महान। जगदम्बा माता की जय। ओम शीतला जगन माता शीतला जगत पिता शीतला जगत धात्री शीतला देवै नमो नमः जगदम्बिका देवै नमो नमः। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा दुर्गा क्षमा स्व धात्री स्वाहा स्वधा नमस्ते श्री अम्बे जगदम्बिका देवै नमो नमः। श्री शीतला देवी महामारी स्वीकार कर लिया प्रकार में आप चलिए पहुंचे महादेव। ओम गंगा सरस्वती वैष्णव जले स्नान शांति साधु कृष्ण स्नान सर्वम श्री शीतला देवी नमो नमः। ओम सिंदूरम शोभनम रक्तम स्वाग्यम शुभवर्धनम शुद्धम कामदम च सुंदरम प्रतिकृताम श्री अम्बे जगदम्बिका देवी नमो नमः। श्री शीतला देवी नमो नमः। श्री लोकतिलापम दीपम दर्शन दीपातु सर्वम श्री शीतला देवी नमो नमः। अम्बा जगदम्बिका देवी नमः। श्री भगवती नारायण जय जय श्री भगवती नारायण श्री भगवान जय श्री। एक खोज ओम अपराध सहस्राणि कृतानि समे दासो दासमत्मं क्षमस्वां परमेश्वरी मावाहनं न जनामि न जनम सर्जनं पूजं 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 च न जनामि न जनम क्षमतां परमेश्वरी अन्यथन शरणास्ति विशरणमं तस्य मातृ कारुण्य भावेन रक्षितत्व परमेश्वरी यन्मे भक्तियुक्तेन। महाराज चले हाँ आओ आओ देखो भाई। हेलो मैं तो आपको पहले बता दूं मैंने 12 बजे मिला हेलो एक चलो टकला हम डाल दो। कहाँ पे कहाँ जी वो लड़का है कहाँ टेंट वाला और स्थाप्यं भुजामि। ओम भूर्भुवः श्री भूमाय नमः यः क्षेत्रे स्थाप्यं भुजामि। ओम भूर्भुवः श्री बुद्धाय नमः यः क्षेत्रे स्थाप्यं भुजामि। ओम भूर्भुवः श्री गुरु बृहस्पति नमः यः क्षेत्रे स्थाप्यं भुजामि। ओम भूर्भुवः श्री शुक्र देवताभ्यो नमः यः क्षेत्रे स्थाप्यं भुजामि। ओम भूर्भुवः श्री शनिश्वराय नमः यः क्षेत्रे स्थाप्यं भुजामि। ओम भूर्भुवः श्री रंगराहवे नमः यः क्षेत्रे स्थाप्यं भुजामि। ओम भूर्भुवः श्री कमकतेभ्यो नमः यः क्षेत्रे स्थाप्यं भुजामि। ओम आगच्छ गच्छ भगवान देव सन चातुर्भोयावत् पूजं करिष्यामि तावत् त्वं सनन्दं भूर्भुवः श्रीः नवग्रह देवताभ्यो नमो नमः। आवाहनं ध्यानं श्री देवादेवताभ्यो नमो नमः। ओम अस्यै प्राण प्रतिष्ठन्तु अस्यै प्राण चरन्तु च अस्यै देवसुते देवसमार्चमामितकञ्चनस्य यावक्षतिष्ठ स्थापयामि ध्यायामि पूजां श्री नवग्रह देवताभ्यो नमो नमः। वरुण देवता ध्यान करो हाथ जोड़ करके। ओम यम ब्रह्मा वरुणेन्द्रुद्मर्तास्तवन्ति वेद साङ्गपत्रमोपनिषद्गायन्तं साङ्गधंस्ते तद्गतेन मनसा पश्यन्ति यं योगिनः यस्सनन्तर्विदुरासुरासुरगणदेवा तस्मिन् नमः। श्री वरुण देवताभ्यो नमो नमः। ओम आगच्छ गच्छ भगवान देवस्थान चातुस्त्र भोयावत् पूजं करिष्यामि तावत् त्वं सनन्तं भूर्भुवः श्री वरुण देवताभ्यो नमो नमः। आवाहनं ध्यानं श्री देवादि देवताभ्यो नमो नमः। श्री वरुण देवताभ्यो नमः। ओम अस्यै प्राण प्रतिष्ठन्तु अस्यै प्राण चरन्तु च अस्यै देवसुदे देवसमार्चमाविद्कचनस्य हतक्षतिष्ठ स्थापयामि ध्यायामि पूजयामि श्री वरुण देवताभ्यो नमो नमः। श्री वरुण देवताभ्यो नमः। ओम तत्व चतुर्मुख ब्रह्मा सतलोक पितामह आगच्छ मंडले अस्वनं मम सर्वार्थ सिद्धिये। ओम भूर्भुवः श्री चतुर्मुख ब्रह्मदेवताभ्यो नमो नमः। ओम श्री सामवेद यजुर्वेद ऋग्वेद अथर्ववेदाय नमो नमः। चतुर्वेदाय नमो नमः। आवाहनं ध्यानं श्री देवादेवताभ्यो नमो नमः। ओम आगच्छ गच्छ भगवान देवस्थान चातुस्र भयावत् पूजं करिष्यामि तावत् त्वं सनन्दं भूर्भुवः श्री ब्रह्मदेवताभ्यो नमो नमः। आवाहनं लंग वंग शंग शंग हंग शह सोऽहं श्री ब्रह्मदेवताभ्यो नमः। प्राण इह प्राण। ओम अंग ह्रिंग क्रोंग यंग रंग लंग वंग शंग शंग हंग शह। ओम श्री ब्रह्मदेवताभ्यो नमः। जीव स्थिता श्री ब्रह्मदेवताभ्यो नमः। जीव स्थिता देवी देवता। ओम श्री ब्रह्मदेवताभ्यो नमः। श्री सोमाय नमः। ईशान देवताभ्यो नमः। इंद्र देवताभ्यो नमः। अग्निदेवाय नमः। यमाय नमः। नृत्य नमः। वरुण देवताभ्यो नमः। वायु देवताभ्यो नमः। अष्टवस्तुवे नमः। एकादश रुद्राय नमः। द्वादश आदित्याय नमः। अष्टवृत्त सर्ववृत्त विश्व देवताभ्यो नमः। यश सप्तयज्ञ अष्टकुलनाग गंधर्व अप्सरा महाकाल दक्ष सप्तगण दुर्गा विष्णु स्वधा मृत्युरोग गणपति आप मारुतगण पृथ्वी देव्यै नमः। गंगा नदी सप्तसागराय नमः। मेरु गदा त्रिशूल वज्र शक्ति दंड खंड पंश अंकुश गौतम भरद्वाज विश्वामित्र कश्यप जमदग्नि वशिष्ठ अत्रि आरुंधति ऐन्द्री कुमारी ब्रह्माणी चामुंडा वैष्णवी महेश्वरी विनायकी। ओम श्री शैलपुत्री दुर्गा देवी नमः। ब्रह्मचारिणी दुर्गा देवी नमः। चंद्रघंटा दुर्गा देवी नमः। कुष्मांडा दुर्गा देवी नमः। स्कंद माता दुर्गा देवी नमः। कात्यायनी दुर्गा देवी नमः। कालरात्रि दुर्गा देवी नमः। महागौरी दुर्गा देवी नमः। सिद्धायनी दुर्गा देवी नमो नमः। नव दुर्गा देवी नमो नमः। ओम आगच्छ गच्छ गच्छ महादेवी सन चातुस्त्र भयावत् पूजं करिष्यामि तावत् त्वं सनन्दं भूर्भुवः श्री नव दुर्गा देवी नमः। आवाहनं ध्यानं श्री महादेवी नमो नमः। ब्रह्मांड सर्वदेवी देवताभ्यो नमो नमः। ओम श्री 33 कोटि देवी देवताभ्यो नमो नमः। ब्रह्मांड सर्वदेवी देवताभ्यो नमो नमः। स्थापयामि ध्यान पूजामि। ओम भूर्भुवः श्री अग्निदेवाय नमः। यः कक्षतिष्ठि स्थापयामि पूजामि। ओम श्री ऋत्वे नमः। यः कक्षतिष्ठि स्थापयामि पूजामि। ओम श्री वरुण देवताभ्यो नमः। यः कक्षतिष्ठि स्थापयामि पूजामि। ओम श्री वायुदेवताभ्यो नमः। यः कक्षतिष्ठि स्थापयामि पूजामि। ओम श्री अष्टवस्वे नमः। एक यः कक्षतिष्ठि स्थापयामि पूजामि। ओम भूर्भुवः श्री एकादश रुद्राय नमः। यः कक्षतिष्ठि स्थापयामि पूजामि। ओम भूर्भुवः श्री द्वादश आदित्याय नमः। यः कक्षतिष्ठि स्थापयामि पूजामि। ओम भूर्भुवः श्री असुवृत्त देवताभ्यो नमः। यः कक्षतिष्ठि स्थापयामि पूजामि। ओम सर्ववृत्त विश्व देवताभ्यो नमः। यः कक्षतिष्ठि नमः विधिविनाश नमः श्री सुता नमः हरनंदना नमः हेरंभाय नमः लंबोदराय नमः श्री कार्तिक वीराय नमः महावीराय नमो नमः द्वादश श्री गणेशाय नमः। यः कक्षतिष्ठि स्थापयामि ध्यान पूजामि। ओम आप मारुतगण यः कक्षतिष्ठि स्थापयामि पूजामि। ओम श्री पृथ्वी देव्यै नमः। यः कक्षतिष्ठि स्थापयामि पूजामि। ओम गंगा नदी यः कक्षतिष्ठि स्थापयामि पूजामि। ओम सप्तसागराय नमः। यः कक्षतिष्ठि स्थापयामि पूजामि। ओम मेरु यः कक्षतिष्ठि स्थापयामि पूजामि। ओम श्री गदा श्री हनुमंताय नमः। गदा यः कक्ष स्थापयामि पूजामि। ओम व्यास नारायण यः कक्षतिष्ठि स्थापयामि ध्यायामि पूजामि। ओम श्री सुखदेव स्वामी याग स्थाप्यम धमजामी। ओम श्री भीष्म नारायण याग स्थाप्यम भुजामी। ओम श्री ध्रुव नारायण याग स्थाप्यम भुजामी। प्रहलाद याग स्थाप्यम भुजामी। ओम श्री महाभैरव याग स्थाप्यम भुजामी। संघार भैरव याग स्थाप्यम भुजामी। अतिकांत भैरव याग जोड़ करके वो षोडश मातृका है, हाथ जोड़ करके माता जी से जो भी गलती हो माता हमें क्षमा कीजिए और हमारे यज्ञ कार्य में आप पधारिए करके बोलो कुल देवी माता। ओम महागौरी पद्मादि सची मेघ सावित्री विजय जय देवसेना सुधा स्वाहा मातृलोक मातृका दृष्टि सहस तुष्टात्मना कुल देवताभ्यो नमः कुल देव्यै नमो नमः। ओम भूर्भुवः श्री गौरी गणेश आवाहनम। ओम भूर्भुवः श्री पद्मः याग क्षेत्र स्थापित भुजामि। ओम भूर्भुवः श्री सची आवाहनम। ओम मेघ आवाहनम। ओम सावित्री आवाहनम। विजय आवाहनम। जय आवाहनम। देवसेना आवाहनम। स्वधा देव्यै नमः आवाहनम। स्वाहा देव्यै नमः आवाहनम। मात्र आवाहनम। लोकमात्र आवाहनम। दृष्टि आवाहनम। सहस्त्र आवाहनम। तुष्टात्मना आवाहनम नमः याग क्षेत्र स्थापन भुजामि। ओम भूर्भुवः श्री देवसेना याग क्षेत्र स्थापन भुजामि। स्वधा देव्यै नमः याग क्षेत्र स्थापन भुजामि। ओम भूर्भुवः श्री स्वाहा देव्यै नमः याग क्षेत्र स्थापन भुजामि। मातृका देवता शांति सत्य पुष्प स्नानं सर्वं श्री गौरगणाधिपत्रम श्री नवग्रह देवताभ्यो नमः वरुण देवताभ्यो नमो नमः। ओम श्री ब्रह्मदेवताभ्यो नमः गंगा सरस्वती रेवा वैष्णवदा जलेष्णाभितोस्मया देव देवता शांति सत्य पुष्प स्नानं सर्वं श्री सामवेद यजुर्वेद ऋग्वेद अथर्ववेदाय नमो नमः चतुर्वेदाय नमो नमः। सर्वांग शुद्धोति स्नानं समर्पयामि। गंगा सरस्वती रेवा वैष्णवदा जले स्नाभितोस्मया देव देवता शांति सत्य पुष्प स्नानं सर्वं समस्त ब्रह्मांड सर्वदेव देवता ब्रह्म 33 कोटि देव देवता ब्रह्म षोडश मातृका देव्यै नमः इष्ट देवता ब्रह्म कुल देवता ब्रह्म कुल देव्यै नमः। सर्वांग शुद्धोति स्नानं सर्वं गंगा सरस्वती रेवा वैष्णवदा जले स्नाभितोस्मया देव देवता शांति सत्य पुष्प स्नानं समर्पयामि। महा ग्रहणादि परमेश्वर वस्त्रम सर्वं श्री गौरगणाधिपत्रम श्री नवग्रह देवताभ्यो नमः वरुण देवताभ्यो नमो नमः। ओम सर्वभूषादिके सौम्ये लोक लज्जा लोक लज्जा लोक लज्जा निवारण मयोपायित तुभ्यं वासि प्रतिकृतां वस्त्रं समर्पयामि। श्री गौरगणाधिपत्रम श्री नवग्रह देवताभ्यो नमः वरुण देवताभ्यो नमः ब्रह्मांड सर्वदेवी देवताभ्यो नमः 33 कोटि देवी देवताभ्यो नमः चतुर्वेदाय नमः श्री ब्रह्म यज्ञोपवीतं धारणादि समर्पयामि। समस्त ब्रह्मांड सर्वदेवी देवताभ्यो नमः 33 कोटि देवी देवताभ्यो नमो नमः यज्ञोपवीतं धारणादि समर्पयामि। महा धारण कीजिए। सिंदूर लगाओ, सिंदूर है कहाँ महाराज तो ही कर रही है। सुंदरम प्रतिकृतां श्री गौरगणाधिपत्य नमो नमः श्री नवग्रह देवताभ्यो नमः। ओम सिंदूरम शोभनं रक्तं शुभाग्यं सुखवर्धनं शुद्धं कामदं च सुंदरम प्रतिकृतां श्री गौरगणाधिपत्रम श्री नवग्रह देवताभ्यो नमः वरुण देवताभ्यो नमः ब्रह्म देवताभ्यो नमो नमः समस्त 33 कोटि देवी देवताभ्यो नमः ब्रह्मांड सर्व देवी देवताभ्यो नमः श्री चतुर्वेदाय नमः सामवेद यजुर्वेद ऋग्वेद अथर्ववेदाय नमो नमः श्री देवादेवताभ्यो नमो नमः सर्व आवाहित देवी देवताभ्यो नमः। कुमकुम कुमकुम कामना दिव्यम कामना कामना का कामना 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 कम संभवाम कुमकुम नर्चितमया देव ग्रहण पुरुष कुमकुम सर्वं श्री गौरगणाधिपत्रम श्री नवग्रह देवताभ्यो नमः वरुण देवताभ्यो नमः दीपं दीपं दर्शयामि दीपं सर्पयामि श्री गौरगणाधिपत्रम श्री नवग्रह देवताभ्यो वरुण देवताभ्यो नमो नमः ब्रह्म देवताभ्यो नमो नमः वरुण देवताभ्यो नमो नमः समस्त ब्रह्मांड सर्व देवी देवताभ्यो नमः 33 कोटि देवी देवताभ्यो नमः श्री चतुर्वेदाय नमः सर्व देवी देवताभ्यो नमो नमः ग्राम के समस्त देवी देवताभ्यो नमः ब्रह्मांड के सर्व देवी देवताभ्यो नमो नमः दीपं दर्शन दीपार्तिं समर्पयामि। आज मंगल ग्रहण पुरुषोत्तम आचमनं समर्पयामि। श्री गौरगणाधिपत्रम श्री नवग्रह देवता वरुण देवताभ्यो नमः सर्व आवाहित देवी देवताभ्यो नमो नमः आचमनं समर्पयामि। धूप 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 वनस्पति रसोद्भूतो गंधस्य गंध गंध गंधोत्माकर सर्वदेवानां धूपयाम प्रतिकृतं धूपं दर्शयामि धूपं समर्पयामि। श्री गौरगणाधिपत्रम श्री नवग्रह देवताभ्यो वरुण देवताभ्यो नमः सर्व आवाहित देवी देवताभ्यो नमो नमः धूपं दर्शन धूपं समर्पयामि। फिर आचमन करो पानी से। ओम सर्व पापम हरं दिव्यं गंगा गंगं निर्मजला च दत्तं ग्रहण पुरुषोत्तमं आचमनं समर्पयामि। श्री देवादेवताभ्यो नमो नमः। प्रसाद भोग लक्ष्मी दाना है। डाल से हे पंचमो डाल दे। उपहारम समयुक्तम नवद्यम प्रतिकृताम नवद्यम समर्पयामि श्री गौरणाधिपत्यं नमो नमः। नीचे रखे ज्यादा नवग्रहाभ्याम ओम सकरा खंड खाद्यानि मधुरम मधुरम स्वादु सदु स्वादुच्युत्माम उपहारम समयुक्तम नवद्यम प्रतिकृताम नवद्यम सर्वम श्री ब्रह्मांड सर्वदेवी देवता ब्रह्मा ग्राम समस्त देवी देवताभ्यो नमः। 33 कोटि देवी देवताभ्यो नमः। नवद्यम ग्रहणादि परमेश्वर नवद्यम सर्पयामि। ओम श्री सामवेद यजुर्वेद ऋग्वेदाय नमो नमः। ओम सकराघ संयुक्तम मधुरम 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 स्वादु सदु स्वादुच्युत्माम उपहारम समयुक्तम नवद्यम प्रतिकृताम श्री चतुर्वेदाय नमो नमः। दूठनो बना दे। चार कर दे, चार पानी कर। तृप्त महात्मने मुख सिद्धादाचमनं समर्पयामि। ओम शीतले तो ओम शीतले शीतले स्वादु शुद्धम जलम जय जलम समस्त देवदेव स्मृतार्थ प्रतिकृताम मुख सिद्धादाचमनं समर्पयामि। सर्व देवा देवताभ्यो नमः। गौरगणाधिपत्य नमः। श्री नवग्रह देवता ब्रह्म वरुण देवताभ्यो नमः। चतुर्वेदाय नमः। सामवेद यजुर्वेद ऋग्वेद अथर्ववेदाय नमः। जलम समर्पयामि। ओम अति तृप्तकरम तो यम सुगंधि विपक्ष्यः तृप्त नित्य तृप्त महात्मने ओम शीतले तुम स्वादु ओम शीतले स्वादु शुद्धम जलम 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 समस्त देव देव स्मृतार्थ प्रतिकृताम मुख सिद्धादाचमनं समर्पयामि। सर्व देवा देवताभ्यो नमो नमः। लावणाची दो लावणाची लावणाची दो वापन आग दे चल बना चल चलो गौरी गणेश पहले गाओ। ओम पुण्य फलम महादिव्यम नागवल दल दलयुतमेलादिचूर्णादि संयुक्तम ताम्बूलम प्रतिकृताम श्री गौरगणाधिपत्य मानवग्रामे। ओम पुण्य फलम महादिव्यम नागवल दल दलयुतमेलादिचूर्णादि संयुक्तम सहस्रितम पूरा पूर्व सहस्र तेन ते तेन त्र समन्तवाप्ते भवे जन्मनि जन्मनि फलप्राप्तार्थ फलं समर्पयामि। श्री गौरगणाधिपत्य नमः। उत्तम फलप्राप्तार्थ फलं समर्पयामि। ओम इदं फलं देव सहस्रितं पूरा पूर्व सहस्र तेन ते तेन त्र समन्तवाप्ते भवे जन्मनि जन्मनि फलप्राप्तार्थ फलं समर्पयामि। श्री गौरगणाधिपत्य श्री नवग्रह नमः। उत्तम फलप्राप्तार्थ उत्तम फलप्राप्तार्थ फलं समर्पयामि। सर्व देवी देवताभ्यो नमो नमः। और एक कुल देवी में चढ़ा दो आपके कुल माता सीधा पकड़ो, सीधा नहीं उल्टा है। ओम इदं फलं देव सहस्रितं पूरा पूर्व सहस्र तेन ते तेन त्र समन्तवाप्ते भवे जन्मनि जन्मनि फलप्राप्तार्थे फलं समर्पयामि। श्री आराध्य देवी इष्ट देवी कुल देवताभ्यो नमः। कुल देव्यै नमो नमः। उत्तम फलप्राप्तार्थे फलं समर्पयामि। श्री अम्बे जगदम्बिका देव्यै नमो नमः। कुल देव्यै नमो नमः। फलं समर्पयामि। हाथ जोड़ो भगवान से सबसे प्रार्थना करो, जो भी भूल चुक हो भगवान, पूजन को त्रुटि हो उसके लिए मैं क्षमा चाहता हूँ करके बोलो। ओम यजाम गणेशम भजाम गणेशम जपाम गणेशम भजाम गणेशम स्मराम गणेशम स्मराम गणेशम नमाम गणेशम नमाम गणेशम लंबोदराय नमस्तुभ्यं सद्मं मोदक प्रिया निर्विघ्नं कुरु मे देव शुभ कार्येषु शुभ कथा कार्येषु सर्वदा गजाननं भूतगणाधिसेवितं कपितजम्बुफलचार भक्षणं उमासुतं शोक विनाशकारिकं नमामि विघ्नेश्वर पाद पंकजं परम धाम परम ब्रह्म परेशं परमेश्वरं। चलो चलो पकड़ो पकड़ो कपूर कट्टिका माता करा हाँ हाथ लगानो। ओम सुप्रकाशो महादीप्तं सर्वतः सहस्मरापहं स ब्रह्मंत्र ज्योति दीपोयां प्रतिकृतां अग्नि ज्योतिराग्न स्वः सूर्य ज्योति ज्योतिः ज्योति सूर्यसो सूर्यसो स्वः अग्नि वर्चसो ज्योति वर्चसो ज्योतिः स्वः सूर्य ज्योति स्वः दीप सहस्रदेवताभ्यो नमः नमः सर्वपंचधर समर्पयामि। भो दीपं देवरूपं कर्म साक्षात् विकृते यावत् कर्म समाप्त सहस्रवदत्र भवः। वो पकड़े ना जैसे अगरबत्ती में गरम हो गया ना, अगरबत्ती पकड़े ना। ओम सुप्रकाश महादीप्तं सर्वतः सहस्रपाहं स ब्रह्मंत्र ज्योति दीपयां प्रतिकृतां अग्नि ज्योति राग्न राग्न स्वाहा सूर्य ज्योति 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 सूर्य स्वाहा अग्नि वर्चसु ज्योति वर्चसु स्वाहा वर्चसु स्वाहा सूर्य ज्योति ज्योति स्वाहा दीप सहस्रदेवताभ्यो नमः नमः सर्व। पंचधर समर्पयामि विभूतिपं देवरूपं कर्म साक्षात् विघ्न कृते यावत् कर्म समाप्त सहस्रवदत्रिस्रो भव। ओम सुप्रकाश महादीप्तं सर्वतः सहस्मरापहं स ब्रह्मंत्र ज्योति दीपयां प्रतिकृतां अग्नि ज्योति राग्न स्वाहा राग्न स्वाहा सूर्य ज्योति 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 सूर्य स्वाहा अग्नि वर्चस्व ज्योति वर्चस्व स्वाहा वर्चस्व स्वाहा सूर्य ज्योति ज्योति स्वाहा दीप सहस्रदेवता नमः नमः सर्व पंचधर समर्पयामि भो दीपं देवरूपं कर्म साक्षात् विघ्न कृते यावत् कर्म समाप्त सहस्रवदत्रिस्रो भव। ओम श्री अंबा जगदंबिका देव्यै नमो नमः। ओम द्रौपदी तारा कुंती माधुरी पंचकन्या देव्यै नमो नमः। अंबे जगदंबिका देव्यै नमो नमः। जलाओ जलाओ उसको जलाओ, कपड़ा डालो, उस कपड़ा डालो। बाती लेकर खींच दे रहेगा। श्री ज्योति दुर्गा देवी नमः। अष्टभुज नारायण दुर्गा देवी, 10 भुजा नारायण दुर्गा देवी, 18 भुजा नारायण दुर्गा देवी प्रसन्नार्थे श्री महाचंडिका नमः प्रसन्नार्थे श्री महाकाली दुर्गा देवी प्रसन्नार्थे सर्व देवी देवताभ्यो नमः प्रसन्नार्थे ग्राम के समस्त देवी देवताभ्यो नमः। श्री राधा कृष्ण नमः लक्ष्मी नारायण श्री महाविष्णु देवताभ्यो नमो नमः। सर्व देवी देवताभ्यो नमो नमः। एतद् श्री मम यजमानस्य नाम लेना गोत्र सुगोत्र, आपका नाम बोलो। गोत्र सुगोत्र, आपका नाम बोलो। गोत्र सुगोत्र श्री अंबे जगदंबिका देवी श्री महाकाली महालक्ष्मी महासरस्वती दुर्गा देवी नमः प्रसन्नार्थे अंबे जगदंबिका प्रसन्नार्थे एतद् श्री श्रीमद् भागवत महापुराण स्मरण श्रवण कारणे श्री सद्गुरुजान मुंचास्पुरुजान नमः। मोक्ष फल प्राप्तार्थे श्री राधा कृष्ण नमः श्री गोपीचंद वल्लभान श्री महाविष्णु देवताभ्यो नमः। एतद् श्री संकल्पित कुर्यात् मंगलम। नीचे डालो। अब तेल डालो, ये पकड़, कम डालेगा थोड़ा सा यह तक डालेगा, बाकी तो चावल डाले, थोड़ा सा मछली रहेगा। ह्रींग क्रोंग यंग रंग लंग वंग संग संग हंग सह शो अहम श्री महादुर्गाय नमः। छंग हंग सह ओम अंग ह्रींग क्रोंग आसाम मूर्ति नाम श्री ज्योति देव्यै नमः मूर्ति नाम प्राण यही प्राण ओम अंग ह्रींग क्रोंग यंग रंग लंग वंग संग हंग सह श्री महादुर्गाय नमः। जीव स्थितः ओम अंग ह्रींग क्रोंग यंग रंग लंग वंग संग हंग सह सर्विंद्राणी महादुर्गाय नमः। सर्विंद्राणी वान मान इस्तिकांग चक्षु स्रोत जिह्वा पान पाद पयुष स्थानी निवागतम सुख सुखम चिरम प्रतिष्ठन्तु स्वाहा। श्री महादुर्गाय नमः। श्री अंबे जगदंबिका श्री महाकाली महालक्ष्मी महासरस्वती अष्टभुजी नारायणी 10 भुजा नारायणी 18 भुजा नारायणी बूढ़ी दुर्गा देव्यै नमः। आराध देवी इष्ट देवी कुल देवता नमः कुल देव्यै नमो नमः। दीपम दर्शयामि दीपम समर्पयामि श्रीमद् राधा कृष्णाय नमः। देवनो कृष्ण ज्योति देव्यै नमः। स्थापयामि ध्यायामि पूजयामि। प्रणाम सब हाँ श्री दुर्गा देव्यै नमः। चलो समया देवी अतः शांतिम संत कृष्ण सर्वं श्री कुलदेव्यै नमः। कुलदेवताभ्यो नमो नमः। सर्वांबा जगदंबिका श्री ज्योति दुर्गा देव्यै नमो नमः। सर्वांग शुभदेवी श्री ज्योति दुर्गा देव्यै नमो नमः। अभिनव समर्पयामि महाफूल मल्याद्रि सुगंधनी मालत्याद्रि वे प्रभुमयानि तानि पुष्पाणि पूजार्थ परमेश्वरी पुष्पं समर्पयामि श्री अंबा जगदंबिका देव्यै नमो नमः। अगर ग्रहण देवे सत्रिह लोक्या त्रिह लोक्या त्रिह लोकतिमिराभं दीपं दर्शन दीपार्थं समर्पयामि श्री अंबा जगदंबिका देव्यै नमो नमः। दीपं दर्शन दीपं समर्पयामि उपहारं समयुक्तं नैवेद्यं प्रतिकृतां नैवेद्यं समर्पयामि श्री नवदुर्गा देव्यै नमो नमः। मैया की जय, बोल ज्योत स्वरूप माता की जय, नव दुर्गा महारानी की जय, भवानी मैया की जय, भुवनेश्वरी माता की जय। देवी स्तन चातुर्स भयावत् पूजं करिष्यामि तावत् तं स्तनन्तं भूर्भुवः श्री कृष्ण गोविंदाय नमः। सर्वांग आवाहनं ध्यानं श्री देवादिदेवताभ्यो नमो नमः। ओम देव देवं जगन्नाथं भक्तग्रहकारकं चतुर्भुजं रमानाथं विष्णु आवाहनं ओम संग चक्र गदा पद्मोर्मा हस्त गरुड़ वाहनम कृष्ण धारणम विष्णु आवाहनम ओम श्री लक्ष्मी नारायण नमः श्री राधा कृष्णाय नमः श्री गोपीचंद वल्लभाय नमः श्री महाविष्णु देवताभ्यो नमो नमः। ओम आग ह्रिंग क्रुंग यंग रंग लंग वंग संग संग हंग छंग सह सोहम श्री महाकृष्णाय नमः। प्राण यह प्राण ओम अंग ह्रिंग क्रुंग यंग रंग लंग वंग संग हंग सह जीव श्री महाकृष्णाय नमः जीव स्थिता। ओम अंग ह्रिंग क्रुंग यंग रंग लंग वंग संग हंग सह सर्व इंद्राणी वान मान स्थिकांग चक्षु स्रोत स्रोत जिव्या पान पद पीयूष स्थानी इवगतम सुखम चिरम प्रतिष्ठन्तु स्वाहा। श्री चौबीसोतार नारायण कृष्णाय नमः। स्थापयामि ध्यायामि पूजयामि। ओम अस्य प्राणा प्रतिष्ठन्तु अस्य प्राणा छन्दु च अस्य देवसुते दिवसो मार्चमामिति कंचनस्य यागक्ष्यतिष्ठ स्थापयामि ध्यायामि पूजयामि। श्री कृष्णाय नमः। श्री गोपीचंद वल्लभाय श्री महाविष्णु देवताभ्यो नमः। वेद जननी महाजननी ओम आगच्छ गच्छ भगवान देवी स्थान चातुर्स्र भयावत् बीजं करिष्यामि तावत् तं शरणं भूर्भुवः श्री वेद माता गायत्री देव्यै नमो नमः। ओम सर्वांग आवाहनम ओम अस्य प्राणा प्रतिष्ठन्तु अस्य प्राणा छन्दु च अस्य देवी मार्चमामिति कंचनस्य वेद जननी गायत्री देव्यै नमो नमः। स्थापयामि ध्यायामि पूजयामि। तस्मनकरण नमः शिवाय शिवाय गौरी वंदन ब्रजवृंद सुरदक्ष धारणास्क श्रीनील कुंठाव सुजय तस्मनकरण नमः शिवाय वशिष्ठ कुंभ गौतम गौतम नंद्र देव चंद्रशेखर चितंद्र सूत्र नरेश्वर तस्मनकरण नमः शिवाय यक्ष सर्पजटाधरा पिनाक हस्त सनातन दिव्या देवा दिगंबर तस्मनकरण नमः शिवाय पंचाक्षित पुण्यम यापलक्षणते शिव लोकमोति शिव सहस्रमोति ते उमा महेश्वर नमः नीलकंठ नमः शिव पार्वत्य नमो नमः। ओम आगच्छ गच्छ भगवान देवस्थाने चातुर्स्र भयावत् पूजं करिष्यामि तावत् तं सनन्तं भूर्भुवः श्री सदम सदा शिवाय नमो नमः। आवाहनम ध्यानम श्री देवादेवता नमः। ओम अस्य श्री प्राणपति चौबीसोता नारायण कृष्ण गोविंदाय नमो नमः। ओम आगच्छ गच्छ भगवान देवस्थान चातुर्स्र भयावत् पूजं करिष्यामि तावत् त्वं सनन्दं भूर्भुवः श्री चौबीसोता नारायण कृष्ण गोविंदाय नमो नमः। ओम आगच्छ गच्छ भगवान देवस्थान चातुर्स्र भयावत् पूजं करिष्यामि तावत् त्वं सनन्दं भूर्भुवः श्री चौबीसोता नारायण कृष्ण गोविंदाय नमो नमः। ओम आगच्छ गच्छ भगवान देवस्थान चातुर्स्र भयावत् पूजं करिष्यामि तावत् त्वं सनन्दं भूर्भुवः श्री चौबीसोता नारायण कृष्ण गोविंदाय नमो नमः। ओम आगच्छ गच्छ भगवान देवस्थान चातुर्स्र भयावत् पूजं करिष्यामि तावत् रंग यंग रंग लंग वंग संग हंग सह सो अहम श्री 24 अवतार नारायण कृष्णाय नमः। प्राण ई प्राण ओम अंग ह्रिंग क्रुंग यंग रंग लंग वंग रंग लंग वंग संग हंग सह श्री 24 नारायण कृष्ण नमः। चक्षु स्रोत जिव्या पान पाद पयुष स्थानी वागतम सुखम चिरम प्रतिष्ठन्तु स्वाहा। श्री 24 नारायण कृष्णाय नमो नमः। स्थापयामि ध्यान पूजामि। ओम अस्य प्राण प्रतिष्ठन्तु अस्य प्राण छन्दु च अस्य देवसुदे दिवसो मार्चमामिति कंचनस्य यागक्षतिष्ठि स्थापयामि भुजं श्री 24 नारायण कृष्णाय नमो नमः। ओम अस्य प्राण प्रतिष्ठन्तु अस्य प्राण छन्दु च अस्य देवसुदे सुधादेव्यै नमः। मादकूले च आगते येषां न विद्यते न गच्छतु पितृरूपं सुधादेव्यै मुक्तं पितृमुक्तम आजंतादि तत्मै आजंतदनंतादि चाचिदं चा गर्भौ पर पीडिताः ते गच्छन्तु मया पितृरूपं सुधादेव्यै पूजं करिष्यामि तावत् तावत् त्वं सनन्दं भूर्भुवः श्री सर्व पितृदेवी देवताभ्यो नमः। आवाहनं ध्यानं श्री देवादेवताभ्यो नमो नमः। पीला चलो करो चलो स्थाप्यं भुजां ओम श्री प्राण प्रतिष्ठन्तु श्री प्राण छन्दु च श्री देवसुदे देवसु मार्चमां कृष्णस्य यागक्षतिष्ठि स्थाप्यं पितृदेवताभ्यो नमः। ओम ओम श्री प्राण प्रतिष्ठन्तु श्री प्राण छन्दु च श्री देव पितृदेवताभ्यो नमः। प्रेत योनि हो प्रेत चास योनि हो यागक्षतिष्ठ स्थाप्यं भुजामि ओम श्री प्राण प्रतिष्ठन्तु श्री प्राण छन्दु च श्री देवी देव। श्री पितृदेवताभ्य नमः स्थाप्यं भुजामि। ओम श्री पितृदेवता ब्रह्मोम श्री प्राण प्रतिष्ठन्तु श्री प्राण श्री दिवसदे दिवसमार्चमामि कंचन वल्लभाय नमः श्री महाविष्णु देवताभ्यो नमो नमः। कुमकुम मन लगा भगवान मनु। ओम श्री सदम सदा शिवाय नमो नमः। गुलाल पहले गुलाल गुलाल चढ़ा अभिरम च गुलालम च चंद्रमेव च व्रणार्चित मया देवता शांति शांति प्रक्षमं सर्वं श्री राधा कृष्णाय नमः। जन्मनि भगवतार्थं समर्पयामि श्री राधा कृष्णाय नमो नमः। भागवत में उठ सकल शुभ कथा कार्येषु सर्वदा गजाननं भूतगणादिसेवितं कपितजं फलचार भक्षणं उमासुतं शोकविनाशकारिकं नमामि विघ्नेश्वर पादपङ्कजं परं धाम परं ब्रह्म प्रेषं परमेश्वरं विधिनिद्रकरं शान्तं पुष्टं कान्तमनन्तकं शूरासुरेन्द्र सिद्धेन्द्र स्तुतं सुदीप्रार्थं सुरपतिरेशं च गणेशं च मंगलाय नमो नमः। पवन पुराण की आरती अति पावन पुराण की आरती अति पावन पुराण की आरती अति पावन पुराण की धर्म भक्ति विज्ञान खान की धर्म भक्ति विज्ञान खान की आरती अति पावन पुराण की आरती अति पावन पुराण की महापुराण भागवत निर्मल महापुराण भागवत निर्मल मुसुभद मुगई गलत फलवी परमानंद सुधारस में फल की आनंद सुधारस में फल की लीला रस रस निधायन की लीला रस रस निधायन की आरती अति पावन पुराण की आरती अति पावन पुराण की धर्म भक्ति विज्ञान खान की धर्म भक्ति विज्ञान खान की कलिमल मथन त्रिपद हरिवारणी कलिमल मथन त्रिपद निवारणी जन्म मृत्यु भव भय भयहारणी जन्म मृत्यु भव भय भयहारणी सेवत संत सुखद सुख कारणी सेवत संत सकल सुख कारणी सुमदस हरि चरित्र गान की सुमदस हरि चरित्र गान की आरती अति पावन पुराण की आरती अति पावन पुराण की विषय विलास विमोह विनाशनी विषय विलास विमोह विनाशनी विमल विराग विवेक प्रकाशनी विमल विराग विवेक प्रकाशनी भागवत तत्व रहस्य प्रकाशनी भागवत तत्व रहस्य प्रकाशनी परम ज्योति परमात्म ज्ञान की परम ज्योति परमात्म ज्ञान की आरती अति पावन पुराण की आरती अति पावन पुराण की धर्म भक्ति विज्ञान खान की धर्म भक्ति विज्ञान खान की परमहंस मुनि मन उल्लासनी परमहंस मुनि मन उल्लासनी रसिक हृदय है रास विलासनी रसिक हृदय है रास विलासनी भक्ति मूर्ति प्रभुदासन की भक्ति मुक्ति प्रभुदासन की। जय राधा कृष्ण भगवान की जय, बालचंद्र भगवान की जय, बोल शंकर भगवान की जय, आरती कुंज बिहारी की, श्री गिरधर श्याम मुरारी की आरती कुंज बिहारी की, श्री गिरधर श्याम मुरारी की आरती कुंज बिहारी की, श्री गिरधर श्याम मुरारी की आरती कुंज बिहारी की, श्री गिरधर श्याम मुरारी की। गले में वैजंती माला, गले में वैजंती माला, बजावे मुरली मधुर बाला, झलकाला। नंद के आनंद नंद लाला, नंद के आनंद नंद लाला। गगन सम अंग कांतिकारी, गगन सम अंग क्रांतिकारी। राधिका चमक रही आली, राधिका चमक रही आली। लतन में ठाढ़े बनमाली, लतन में ठाढ़े वनमाली। भ्रमर सी अलग कस्तूरी तिलक, चंद्र सी झलक ललित छवि श्यामा प्यारी की। श्री गिरधर श्याम मुरारी की आरती कुंज बिहारी की। श्री गिरधर श्याम मुरारी की। कनक में मोर मुकुट बिलसे, कनक में मोर मुकुट बिलसे। सुन दीन भिखारी की। श्री गिरधर श्याम मुरारी की आरती कुंज बिहारी की। श्री गिरधर श्याम मुरारी की आरती कुंज बिहारी की। श्री गिरधर श्याम मुरारी की आरती कुंज बिहारी की। श्री गिरधर श्याम मुरारी की। राधा कृष्ण भगवान की जय, बापे बिहारी भगवान की जय, वो शंकर भगवान की जय, विश्वनाथ भगवान की जय, दुर्गा महारानी की जय, ग्राम के समस्त देवी देवताओं की जय, बोल शीतला मैया की जय, समस्त देवी देवताओं की जय, श्रीमद् भागवत महापुराण की जय। कर्पूर गारम करुणावतारम संसार सारम भुजगेंद्रहारम सदा वसंतम हृदयारविंदे।